श्रेयति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः सर्वोपप्लवरहित प्रज्ञान घन प्रत्यगर्थो ब्रह्मैवाहमस्मि। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। तत्राहुः चोदयन्ति यदयं वायुः एकः एक इवैव एक एव भवते अथ कथम् अध्यर्थशब्दः इति। यदस्मिन् इदं सर्वम् यदस्मिन् इदं सर्वम् अध्यार्थनोत् अस्मिन् वायो सति इदं सर्वम् अध्यार्थनोत् अधिबुद्धिं प्राप्नोति। इदानीम् अध्यर्थमिति शब्दः उक्तः। वायुः एकेव अस्ति खलु। वायुः एकः चेत् एकः इति शब्दप्रयोगः कर्तव्यः। अध्यर्थशब्दः किमर्थं प्रयुक्तः इति प्रश्ने अत्र अध्यर्थो नाम अध्यर्थ नाम अर्धमिति न अर्थः। अध्यर्थशब्दस्य अर्थः उच्यते अर्धेन सहितः अर्धेन अध्यर्थं नाम सामान्यतः कः अर्थः अर्धेन सहितः एकः इति अर्थं स्वीकृत्य प्रश्नः। अध्यर्थशब्दस्य अर्धेन सहितः एकः इति न अर्थः परन्तु कः अर्थः इत्युक्तौ वायौ जगत् सर्वं वृद्धिमाप्नोति। वायौ इदं जगत् परिदृश्यमानं जगत् वृद्धिम् आप्नोति इति कृत्वा अध्यर्थम् इत्युच्यते। इति अध्यर्थशब्दः यौगिकः इत्युक्तम्। अस्मिन् वायौ सति इदं सर्वम् अध्यार्थनोत् अधिरुद्धिं प्राप्नोति। अधिबुद्धिं न अधिरुद्धिं प्राप्नोति। वायौ सति अस्मिन् वायौ सति इदं सर्वं परिदृश्यमानं जगत् वृद्धिं प्राप्नोति इति कृत्वा तेन अध्यर्थः वायुः भवति। अध्यर्थशब्दः यौगिकः। इदानीं सः एकः देवः कः इति पृष्टे वायुः सति इदं कथमः एको देव इति प्राण इति। स प्राणः ब्रह्म सर्वदेवात्मकत्वात् महद्ब्रह्म इत्यादि अनन्तरं किमस्ति इत्यादित्याचक्षते ब्रह्म सर्वदेवात्मकत्वात् महद्ब्रह्म ब्रह्म यदित्याचक्षते तद् समीचीनं। हिरण्यगर्भः सः एकः कः इति पृष्टे हिरण्यगर्भः इत्युक्तं। प्राणदेवः हिरण्यगर्भः तस्मिन् प्राणे एव प्राणदेवतायामेव तस्यां प्राणदेवतायामेव नाम रूप कर्म गुण शक्तिभेदेन विविध रूपैः देवताः आविर्भूताः सन्ति। अतः तत् प्राणं ब्रह्म यत् इति च व्यवह्रियते इत्यर्थः। तद् ब्रह्मशब्देन व्यवह्रियते यत् शब्देनापि व्यवह्रियते। किमर्थं
व्यवह्रियते तस्मिन्नेव प्राणे नाम रूप कर्म गुण शक्ति भेदेन विविध रूपमापन्नाः देवताः तत्रैव आविर्भवन्ति इति कृत्वा तेन ब्रह्म सः प्राणः ब्रह्म सर्वदेव सः प्राणः कथं सर्वदेवात्मकत्वात् महदिति ब्रह्म इति यदिति परोक्षाभिधायकेन शब्देन देवानामेतत् किम् हिरण्यगर्भः उच्यते वा? हिरण्यगर्भः हिरण्यगर्भस्य विषये उच्यते। हिरण्यगर्भविषये उच्यते तद् हिरण्यगर्भ एव ब्रह्म इति शब्देन उच्यते। कुतः? सर्वदेवात्मकत्वात्। यदिति शब्देनापि उच्यते प्राणः ब्रह्म। कुतः प्राणः ब्रह्म कथं भवति? ब्रह्म अन्यत् प्राणः अन्यः खलु, हिरण्यगर्भः अन्यः ब्रह्म अन्यत् खलु। तत् कथं ब्रह्म शब्देन उच्यते इत्युक्तौ सर्वदेवात्मकत्वात्। यः सर्वात्मकः सर्वदेवात्मकत्वात् महदिति ब्रह्म इति यदिति इति च आचक्षते। महत् ब्रह्म यदिति आचक्षते, यदिति तद् ब्रह्म आचक्षते। कुतः? परोक्षाभिधायकेन शब्देन देवानाम् एतदेकत्वम् नानात्वं च अनन्तानां देवानां निविष्टेष्वन्तर्भावः तेषामपि त्रयस्त्रिंशदादिषु उत्तरोत्तरेषु यावदेकस्मिन् प्राणे प्राणस्यैव च एकस्य सर्वोऽनन्तसंख्याकः विस्तरः एवम् एकश्चानन्तश्च अवान्तरसंख्याविशिष्टश्च प्राण एव तत्र च देवस्य एकस्य नाम रूप कर्म गुण कर्म शक्ति भेदो अधिकार भेदा। सः इदमुक्तं खलु एक एव प्राणः हिरण्यगर्भः नाम रूप कर्म गुण शक्ति भेदेन विविध रूप देवता रूपेण आविर्भवति इत्यादि मुक्तम्। किमर्थम् आविर्भवति इति शब्देन देवानाम् एतदेकत्वम् सर्वे देवानाम् एतदेकत्वं नानात्वं च देवानाम् एकत्वमपि वर्तते नानात्वमपि वर्तते। नानात्वम् उक्त त्रयश्च त्रि च नानात्वं कथम्? अनन्तानां देवानां निविति संख्या विशिष्टेष्वेव यद्यपि देवाः 33 इति नास्ति 3306 अपि नास्ति देवाः अनन्ताः अनन्तानामपि देवानां निवित संख्या विशिष्टेषु प्रथमम् अन्तर्भावः कृतः। अनन्तानां देवानां प्रथमं कुत्र संकोचः कृतः? 3306 मध्ये प्रथमं संकोचः कृतः। अनन्तानां देवानां निवित संख्या विशिष्टेषु अन्तर्भावः तेषामपि 33 उत्तरोत्तरेषु प्राणपर्यन्तम् आगतम्। नाम अनन्तानां देवानाम् एकस्मिन् प्राणे अन्तर्भावः हिरण्यगर्भे अन्तर्भावः कृतः। प्राणस्य चैव एकस्य सर्वः अनन्तसंख्या। इदानीं अनेन प्रतिपादनेन किं जातम्? अनन्ताः देवाः एकस्मिन् प्राणे अन्तर्भूताः इत्युक्तौ अयं विस्तारः यः अनन्तानां देवानां यः विस्तारः सः एकस्यैव प्राणस्यैव विस्तारः इति जातम् खलु। अस्यैव विस्तारो जातः प्राणस्य। एवञ्च उत्तरोत्तरं यावदेकस्मिन् प्राणे प्राणस्यैव च एकस्य सर्वः अनन्तसंख्याकः अनन्तसंख्यातो विस्तरः एवम् एकश्च अनन्तश्च अवान्तरसंख्या विशिष्टश्च प्राण एव। एकोऽपि प्राण एव अनन्तश्च एव। कुतः? प्राणस्यैव खलु। घटः मृद्वा न वा? घटस्य विकारः। यद्यपि घटः मृत् घटो न भवति परन्तु घटः अवश्यं मृत् भवति। कारणधर्मस्तु कार्ये अनुवर्तते इति कृत्वा अयं हिरण्यगर्भः एव एकः अनन्तश्च अवान्तरसंख्या विशिष्टश्च। नाम 33 षट् त्रीणि कौ इत्युक्तं सोऽपि हिरण्यगर्भ एव प्राण एव। तत्र च देवस्य एकस्य नाम रूप कर्म गुण शक्ति भेदः
कथं विरुद्धं खलु एकस्यैव नानात्वम् एकस्यैव एकत्वम् इति कथम् इत्युक्तौ एकस्यैव देवस्य प्राणस्य नाना रूप कर्म शक्तिभेदेन भेदः इत्यर्थः भेदकसहकारेण इदानीं तस्यैव प्राणस्य ब्रह्मणः पुनः अष्टधा भेदः उच्यते पृथिवी एव यस्य देवस्य आयतनम् आश्रयः इति इदानीं किमर्थं श्रुतिः उपक्रमते प्राणात्मक हिरण्यगर्भस्य पुनः तस्यैव प्राणात्मकं यद् ब्रह्म महद्ब्रह्म तस्य अष्टधा भेदः उच्यते तस्य हिरण्यगर्भस्य अष्टधा भेदः तस्यैव प्राणस्य ब्रह्मणः इति सामानाधिकरण्यं ब्रह्मणः इति न प्राणरूपस्य ब्रह्मणः पुनः अष्टधा भेदः उपदिश्यते कथम् अष्टधा यस्य देवस्य पृथिवी आश्रयः पृथिवी एव यस्य देवस्य आयतनम् आश्रयः अग्निः लोकः यस्य लोकयति अग्निना इति लोकः पश्यति इति अग्निना पश्यति इत्यर्थः मनोज्योतिः मनसा ज्योतिषा संकल्पयति संकल्प विकल्पादि कार्यं करोति यः सोऽयं मनोज्योतिः पृथिवी शरीरः अग्निदर्शनः मनसा संकल्पयित पृथिव्यभिमानी कार्यकरणसङ्घातवान् देवः इत्यर्थः स एवं विशिष्टं वै तं पुरुषं यो विजानीयात् सर्वस्य आध्यात्मिकस्य कार्यकरणसङ्घातस्य आत्मनः परम् अयनं परः आश्रयः तं परयनं मातृकेन रुधिररूपेण क्षेत्रस्थानीयेन बीजस्थानीयस्य पितृस्थानस्यापि मज्जाशुक्ररूपस्य परमयनं कारणात्मनश्च स वै वेदिता स्यात् य एतदेतं वेत्ति स वै वेदिता पण्डितः स्यात् स वै वेदिता पण्डितः स्यात् इत्यभिप्रायः अस्य अभिप्रायः महान् कठिनो नास्ति यस्य देवस्य प्राणात्मकस्य हिरण्यगर्भस्य पृथिवी आश्रयरूपेण वर्तते पृथिवी आश्रये अग्निः लोकः अग्निद्वारा पश्यति इत्यर्थः सः हिरण्यगर्भः अग्निद्वारा पश्यति हिरण्यगर्भः वर्तते तस्य नेत्रस्थानीयं सर्वोऽपि प्रपञ्चः तस्मिन् हिरण्यगर्भे वर्तते तस्य नेत्रस्थाने किमस्ति अग्निः पृथिवी सर्वापि शरीरम् आश्रयरूपेण वर्तते अग्निः दर्शनसाधनमस्ति मनः ज्योतिः मनोरूप ज्योतिषा संकल्प विकल्पात् कार्यं करोति आहो तम् इदानीं कुत्र स्मः भो पृथिवी शरीरः किमुक्तं भवति पृथिवी शरीरः अयं पृथिवी शरीरः तस्य शरीरं यस्य आयतनमित्यस्य तात्पर्यमुच्यते यः पृथिवी शरीरः अग्निदर्शनः मनसा संकल्पयिता पृथिव्यभिमानी कश्चित् कार्यकरणसङ्घातवान् देवः इत्यर्थः पृथिव्यभिमानी कश्चन कार्यकरणसङ्घातवान् देवः समीचीनम् इदानीं यः पुरुषः इदानीम् उपासकः यं हिरण्यगर्भाख्यं प्राणाख्यं हिरण्यगर्भं देहेन्द्रियसङ्घातस्य आश्रयतया इदानीम् उक्तं खलु इदं प्रारम्भः उच्यते यथा अस्माकं देहेन्द्रियादिकं वर्तते तस्यापि देहेन्द्रियादिकं वर्तते परन्तु तस्य देहः नाम पृथिवी एव देहः तस्य इन्द्रियं नाम अग्निरेव इन्द्रियम् इति यः एवं रीत्या तमपि एकं देहेन्द्रियादिसङ्घात् आश्रयतया तं प्राणं पश्यति अहं देहेन्द्रियसङ्घातस्य आश्रयतया आत्मानं पश्यामि एवं हिरण्यगर्भस्यापि देहेन्द्रियादिसङ्घात् हिरण्यगर्भोऽपि कस्यचित् देहेन्द्रियस्य सङ्घातस्य अधिष्ठाता सः किं तस्य देहं मात्रं तस्य देहः अग्निः तस्य चक्षुः इति यः पश्यति तमपि कस्यचित् देहेन्द्रियसङ्घातस्य आश्रयता मातृवशात् मांस रुधिराणि
पितृवशात् अस्थिमज्जा शुक्रादीनि इदं मध्ये अधिकं कार्यकरणसङ्घातवान् देवः इत्यर्थः। पृथिव्यभिमानी सः देवः यः हिरण्यगर्भः अस्ति खलु सः हिरण्यगर्भः सोऽपि कार्यकरणसङ्घातवान्, परन्तु तस्य कार्यकरणसङ्घातः मदपेक्षया विलक्षणः। य एवं विशिष्टं तं वै पुरुषं यो विद्यात् सर्वस्य आत्मनः कथम् आध्यात्मिकस्य कार्यकरणसङ्घातस्य आत्मनः परमयनं परम् आश्रयः संपरायणं मातृजेन मांसरुधिररूपेण क्षेत्रस्थानीयेन बीजस्थानीयस्य पितृजस्य अस्थिमज्जा शुक्ररूपस्य परमयनं कारणात्मनश्च स वै वेदितास्य। शुरु भाष्यकारः कथं शरीरविभागं कृत्वा दर्शयन्ति। सः सोऽपि देहेन्द्रियसङ्घातवान् इति ज्ञातव्यम्। देहेन्द्रियसङ्घातस्य एवमेव वक्तव्यं, तत्रापि त्वग्रुधिरमांसादिः क्षेत्रस्थानं बीजस्थानं च अपेक्षते। इदं सर्वं तत्रापि वक्तव्यं। मम अत्र यत् शरीरमस्ति तत्रापि वक्तव्यं। तदा इदं देहं देहेन्द्रियसङ्घातं त्वग्रुधिरमांसादि मांसाद्याश्रयतया एवं अस्थिमज्जाश्राद्याश्रयतया च यथा अहं जानामि तथा तस्यापि शरीरस्य ज्ञानं तथा करोमि चेत् यः उपासते सः किं भवति? इदानीं भाष्यं इतोपि सम्यक् पठन्तु। भाष्यपठनादेव इतोपि स्पष्टम् अवगम्यते। पृथिवीशरीरः अग्निदर्शनः मनसा सङ्कल्पयित पृथिव्यभिमानी कार्यकरणसङ्घातवान् देवः एवं विशिष्टं तं पुरुषं यो विद्यात् सर्वस्य आत्मनः आध्यात्मिकस्य कार्यकरणसङ्घातस्य आत्मनः परमयनं परम् आश्रयः। उक्तं खलु एकं वस्त्रं स्वीकर्तव्यं, तस्मिन् वक्षे चतुष्कोणाद्याकारेण अस्मदादीनां देहादयः सन्ति। एते अध्यात्मशरीराः अध्यात्मशरीराणि। इमानि सर्वाणि शरीराण्यपि एकस्मिन् शरीरे अन्तर्भूतानि सन्ति। इति कृत्वा तत् कार्यकरणसङ्घातस्य आत्मनः परमयनं तत् परम् आश्रयः तं परायणं मातृजे क्षेत्रस्थानीयेन बीजस्थानीयस्य पितृजस्य अस्थिमज्जा शुक्ररूपस्य परमयनं सर्वस्यापि खलु। इदं खलु मातृजम् इदं मातृजं पितृजं च मातृजस्य मासरुधिररूपस्य रुधिररूपेण क्षेत्रस्थानीयस्य एवं पितृस्थानीयस्य पितृस्य मज्जा शुक्ररूपस्य इदमेव खलु देहेन्द्रियसङ्घातो नाम। इदं द्वयं पितृस्थानं मातृस्थानं क्षेत्रस्थानं बीजस्थानम् इदं सर्वं मिलित्वा देहः उत्पद्यते। एतेषां सर्वे एतावत् जगतीतले सर्वे देहाः एतादृशाः एव। एतेषां सर्वेषां परम् आयतनम् एकं भवति। तत् किं? हिरण्यगर्भः। पूर्वं किञ्चित् मया उक्तं तथा मास्तु। नाम तत्रापि शुक्ररुधिरादिकम् अस्ति वा न वा इदानीं चर्चा मास्तु। परन्तु यानि शरीराणि लोके अनुभूयमानानि पितृस्थानीयेन मातृस्थानीयेन रुधिरादिना एवं शुक्रादिना व्यापृतानि खलु। इदं स्थानद्वय सम्मिलितानि। एतादृशदेहा सर्वे तस्मिन् एतेषां सर्वेषां देहानां यद् परमम् आयतनं एकं वस्त्रं, तस्मिन् वस्त्रे वस्त्रं हिरण्यगर्भश्चेत् तस्मिन् वस्त्रे सर्वे तन्तवः यथा चतुष्कोणाकारेण वर्तन्ते एवं हिरण्यगर्भ इदानीम् एतेषां सर्वेषां तन्तूनाम् आयतनं किं? पट एव। सर्वेषां तन्तूनाम् आयतनं परम् आयतनं किं? पटः एव इति तेषां देहसङ्घाति देहेन्द्रियसङ्घातवतां पुरुषाणाम् आयतनं किं? हिरण्यगर्भः। अनेकमुक्तं भवति हिरण्यगर्भः अस्मात् विलक्षणो नास्ति इत्यवगतम्। तन्तुपेक्षया पटः अतिरिक्तो नास्ति, तन्तूनां समूहे एव। एवं देहेन्द्रियादीनां सर्वेषां समूहे सति यत् स्वरूपम् उत्पद्यते सः हिरण्यगर्भः इति यः विजानाति
अत्र श्रुत्यर्थः सावधानतया योजनीयः। पश्यन्तु कार्यसङ्घात् एवं विशिष्टं तं पुरुषं यो विद्यात् विजानीयात् सर्वस्य आत्मनः आध्यात्मिकस्य आध्यात्मिकस्य नाम इदानीम् अस्माभिः देहे अनुभूयमानस्य कार्यकरणसङ्घातस्य आत्मनः परम् आयतनं परम् आश्रयः तं परायणं मातृजेन त्वं मांसरुधिररूपेण क्षेत्रस्थानीयेन बीजस्थानीयस्य पितृस्थानस्य अस्थि मज्जा शुक्रस्थानीयस्य परम् आयतनं कारणात्मनश्च स वै एवं रूपेण यः जानाति स एव वेदिता स्यात् य एतदेवं वेत्ति स वै वेदिता पण्डितः स्यादित्यभिप्रायः। याज्ञवल्क्य त्वं तम् अजानन्नेव पण्डिताभिमानीत्यभिप्रायः। तं जानासि वा इति पृच्छति विदर्भः। तं न यदि तद्विज्ञाने पाण्डित्यं लभ्यते वेद वा अहं तम् इदानीं यदि तद्विज्ञाने पाण्डित्यं लभ्यते वेद वा अहं तं पुरुषं सर्वस्यात्मनः परायणं यमात्थ यं कथयसि तमहं वेद तत्र शाकल्यस्य वचनं च द्रष्टव्यम्। यदि त्वं वेत्थ तं पुरुषं ब्रूहि किं विशेषणोऽसौ शृणु यद्विशेषणस्तः। प्रश्नत्रयोः तात्पर्यम् अवगतं खलु? इदानीं सवैवे हे याज्ञवल्क्य अहं देहेन्द्रियसङ्घातस्य परमाश्रयं प्राणदेवतां विजानामि। सः किं वदति विदर्भः? देहेन्द्रियसङ्घातस्य पराश्रयभूतः देहेन्द्रियसङ्घातानां परम् आश्रयः तादृशं प्राणदेवतां तादृशीं प्राणदेवताम् अहं जानामि त्वं जानासि वा इति शाकल्यः अपृच्छत्। तदा याज्ञवल्क्यः वदति हे शाकल्य शारीरपुरुषं प्रति पृच्छसि वा इति चेत् शाकल्य शारीरपुरुषं प्रति पृच्छसि वा इत्युक्तौ यदि शाकल्यपुरुषं शारीरपुरुषं त्वं पृच्छसि अहं तं जानामि इति याज्ञवल्क्यः समाधानं का देवता तस्य इति समाधानमिदम्। इतः परं का देवता तस्याः प्राणदेवताया तस्य प्राणस्य अभिमानिनी देवता का इति पृष्टन् अमृतमित्योः वाच इति अग्रिमं समाधानम्। यदि तद्विज्ञाने पाण्डित्यं लभ्यते वेद वा अहं तं पुरुषं सर्वस्य आत्मनः परायणं यमात्थ त्वं यं कथयसि तद्विज्ञाने एव मम पाण्डित्यम् आविर्भवति चेत् भवान् किं चिन्तयति तद्विज्ञानादेव मम पाण्डित्यम् आविर्भवति इति। अहं तादृशम् आत्मानं जानामि वेद वा अहं तं पुरुषं सर्वस्य आत्मनः परायणं यमात्थ यं त्वं कथयसि तमहं वेद तत्र शाकल्यस्य वचनं शाकल्यस्य वचनं च द्रष्टव्यम्। यदि त्वं वेत्थ तं पुरुषं ब्रूहि किं विशेषणोऽसौ। यद्यपि अयं प्रश्नः न पृष्टः परन्तु प्रश्नः अयं कल्पनीयः। शृणु यद्विशेषणः सः स अयं शारीरः पार्थिवंशः शरीरे भवः शारीरः मातृज कोशत्रयरूपः इत्यर्थः स एष देवः यस्त्वया पृष्टः हे शाकल्य किन्तु अस्ति तत्र वक्तव्यं विशेषणान्तरं तद्वदैव पृच्छवा इत्यर्थः। तत्र शाकल्यस्य वचनं च द्रष्टव्यम्। यदि त्वं वेत्थ तं पुरुषं ब्रूहि भवान् जानासि चेत् ब्रूहि किं विशेषणोऽसौ शृणु यद्विशेषणः सः यद्विशेषणस्तः य एवायं शारीरः शरीरः पार्थिवांशः शरीरे भवः शारीरः मातृज कोशत्रयरूपः इत्यर्थः। स एष देवः यस्त्वया पृष्टः हे शाकल्य किन्तु अस्ति तत्र वक्तव्यं विशेषणान्तरं तद्वद इति हे शाकल्य स एवं प्रक्षोभितः अमर्षवशकः आह। अत्र एतावता अस्य तात्पर्यं वदामि। त्वं प्राणदेवतां जानासि वा इति पृष्टवान् शाकल्यः। तदा किम् उक्तवान् अयम् अहं जानामि। ततः प्राणदेवः कोऽपि नास्ति शारीरः पुरुषः इति समाधानम् उक्तवान्। मध्ये कथा योजिता तस्य तात्पर्यं प्रथमं श्रुत्वा अनन्तरं तद् योजनीयम्। शारीरः पुरुषः इति प्राणदेवः कः शारीरः पुरुषः इति समाधानम् उक्तवान्। शारीरः पुरुषः इति समाधानम् उक्तवान्। यदा शारीरपुरुषः समाधानम् उक्तवान् तस्य एवं तर्हि तस्यापि
शारीरस्य पुरुषस्य देवः कः इति तस्य का देवता तस्य इति प्रश्नं पृष्टवान्। तदा प्राणस्य अधिष्ठातृदेवः कः इति प्रश्ने किं समाधानम् उक्तवान्? अमृतमिति याज्ञवल्क्यः। काम एव हृदयोष इदं तत्र मध्ये कश्चन अनयोः कश्चन इदं जातं, वादो जातः। कः वादः? इदानीं कदाचित् द्वयोः वादो भवति चेत् कदाचित् समीचीनं समाधानं वदति चेदपि कोपः याति। किं मम प्रश्नस्यापि समाधानं वयं वदति इत्यपि कोपः याति। समाधानं नोच्यते चेदपि विदुषः कोपः याति। इदानीं शाकल्यस्य तु कोपः आगतः। वस्तुतः याज्ञवल्क्यः व्युत्पन्नः, वस्तुतः समीचीनान् समाधानान् वदति इति कृत्वा इदानीं स्वकीयम् अमर्षप्रयुक्तं कोपं दर्शयन्नाहतः किं यं यं प्रश्नं पृच्छति सर्वेषां समाधानं वदति। यत् किन्तु अस्ति तत्र वक्तव्यं विशेषणान्तरं तद्वद। प्रथमम् एवं एवं पृच्छतु, अस्ति प्राणः, सः शारीरः पुरुषः इत्यादिकम् उक्तवान्। भवता अहं सन्तोषं न प्राप्नोमि, अत्र विशेषणं इतोपि वक्तव्यम् अस्ति, तत्र वक्तव्यं विशेषणान्तरं तद्वद इत्युक्तः। तदा हे शाकल्या स एवं प्रक्षोभितः अमर्षवशकः आह। एतादृश अभिप्रायः पश्यतु। तदा याज्ञवल्क्यः किं कृतवान्? मया अहं समाधानं वक्तुम् इच्छामि। शाकल्यस्य किम् अपेक्षते? तं प्राणरूपं ब्रह्म स्वीकृत्य तत्र इतोपि विशेषाः वक्तव्याः इति अस्य अभिप्रायः। याज्ञवल्क्यस्य कः अभिप्रायः? ये विशेषाः वक्तव्याः त्वं पृच्छ, इदं विशेषं तद् विशेषं वदामि। तेन किं भवति? तस्य परीक्षा भवति। इदानीं गुरुजी आप कारक पढ़ाइए। कारक मतलब तुम पहले कारक मतलब समझ लो, तब मैं कारक पढ़ाऊंगा। कारक उसको एक अक्षर भी नहीं आता है। गुरुजी कारक पढ़ाइए, गुरुजी महाभाष्य पढ़ाइए। तर्हि सः किं द्रष्टव्यः? तर्हि महाभाष्य कौन लिखा है यही पूछेंगे ना। महाभाष्ये टीकानि एवं सामान्य प्रश्नः। तदा तादृश प्रश्नाः शाकल्यमुखेन वाचनीयाः इत्यभिप्रायेण मया यः विशेषः वक्तव्यः, मद्मुखात् यं विशेषं भवान् श्रोतुमिच्छति तान् विशेषान् पृच्छ इत्युक्तवान्। तर्हि अयं तु विशेषान् न जानाति इति कृत्वा अयं प्रक्षोभितो जातः, कोपः आगतः। एवं प्रक्षोभितः अमर्षवशकः आह। अतः अत्र अर्दित इव गजः तस्य शारीरस्य का देवता इति। इदानीं प्रश्नः त्वया प्रष्टव्यः, यद् मया समाधानं वक्तव्यं। यं मन्मुखात् यान् विशेषान् भवान् वाञ्छसि तद् वक्तव्यम्। इदानीं तर्हि भाष्यकारः एवं कथने स्वरे विशेषं वदन्ति, कस्य का देवता इति प्रश्नस्य। एवं सामान्यं कस्य का देवता इति प्रश्ने तस्य कोपादयं पृच्छति, तस्य का देवता इति। यस्मान् निष्पद्यते यः सा तस्य देवते यस्मिन् प्रकरणे विवक्षितः। अस्मिन् प्रकरणे यस्मात् यन् निष्पद्यते यः यस्मात् निष्पद्यते सः अस्य देवता इत्यर्थः। मत्तः यन् निष्पद्यते अहं तस्य देवः इत्यर्थः। अस्मिन् प्रकरणे तादृशीं व्याप्तिं स्वीकृत्य अयं ग्रन्थः योजनीयः इति भवति। यस्मान् निष्पद्यते यः सा या देवता यस्मान् निष्पद्यते सा तस्य देवता इत्यस्मिन् प्रकरणे विवक्षितः। अमृतमिति होवाच। अमृतमिति भुक्तस्य अन्नस्य रसः मातृजस्य लौहितस्य निष्पत्तेर्हेतुः। एवं खलु अमृतमिति किम्? अमृतमिति जलमुच्यते। जलम् इमम् अमृत पंचदेवता पूजा मया इतः पूर्वमपि उक्तं। लं पृथ्वी तत्त्वात्मने इत्यादि स्थलेषु मंत्रशास्त्रे वम् अमृततत्त्वात्मने नैवेद्यं परिकल्पयामि इति वदन्ति। वम् अमृततत्त्वा तत्र अमृतशब्दस्य जलमित्यर्थः, जलतत्त्वम्। अमृतशब्दः अमरकोशेऽपि अमृतशब्दः जलपर्यायतयापि प्रसिद्धः। सर्वम् अमृतं नाम किं लोके अमृतशब्दस्य मधुरेऽपि अर्थः अस्ति, परन्तु कोशात् कथम् अवगम्यते? तस्य जलपर्यायता तदेव तत्र। तस्मिन् तस्य भुक्तस्य अन्नस्य रसः मातृजस्य लोहितस्य निष्पत्तेर्हेतुः। भुक्तस्य अन्नस्य यः रसः भवति खलु सः मातृजस्य लोहितस्य निष्पत्तेर्हेतुः।
तस्मात् अन्नरसात् लोहितं निष्पद्यते अन्नं तत्र छान्दोग्ये आगतं खलु छान्दोग्ये उक्तस्य अन्नस्य अशितमन्नं त्रेधा विधीयते अन्नमशितं त्रेधा विधीयते इति उपरि तस्य रसः आगच्छति अन्न तैत्तिरीयेऽपि रसो वैसः न अन्नमयं हि सौम्यमनः अन्नमयं सौम्यमनः इति तैत्तिरीयेन भवति अन्नमयकोशः अन्नमयकोशः इत्यस्य भाष्यकारैः किं विवरणं कृतम् अन्नरसात्मकः कोशः सः अन्नेन अन्नभक्षणेन यद् रसं सारः शरीरे निष्पद्यते तदुपाधिकः जीवः इत्यर्थः भुक्तस्य अन्नस्य रसः मातृकस्य लोहितस्य निष्पत्तेः हेतुः तस्मात् अन्नरसात् लोहितं निष्पद्यते स्त्रियां श्रितं ततश्च लोहितमयं शरीरं टीकाश्रयं समानम् काम एव यस्याय तेन पश्यतु तेन किमुक्तं प्राणः देवः प्राणः कः इति पृष्टवान् अमृतमिति सः होवाच प्रश्नस्य समाधानस्य च काचित् गतिः श्रुतिः खलु श्रुतिः एवमेव भवति स प्राणस्य का देवता तस्य इति उक्तवान् अमृतमिति होवाच अमृतमिति होवाच इत्यस्य अमृतं कथं तस्य देवः इत्युक्तौ अमृतं भो भुक्तस्य अमृतशब्देन भुक्तस्य अन्नस्य रसः विवक्षितः सः रसः एव तत्र बीजस्थानीयेन पितृस्थानीये बीजस्थानं यद् वर्तते तत्र शुक्रादिरूपेण तद्वशादेव अत्र मातृस्थानीये आधारस्थाने तद् रुधिरादिरूपेण परिणमते इति कृत्वा तस्य अमृतमिति शब्देन व्यवहारः अत्र अद्य तु अत्रैव स्थापयामः एके आगताः अस्य अनुवर्तनं श्वः कुर्मः ओम शांति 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 हरि ओम तत्सत् श्री रामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।